धर्मः सर्वधर्माणां भवतः परमो मतः जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभं देवदेवमनन्तं पुरुषोत्तमं नाम सहस्रेण पुरसादोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् गायन्यस्तमन्नमस्त्यश्चं यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वर योगाध्यक्षं स्तवन्नित्यं सर्वदुःखादिगामवे ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् योगनाथं महद्भूतं सर्वभूतभवोद्भवम् मे सर्वधर्माणां धर्मादिक्तमो मतः भक्त्या पुण्डरीकाक्षं स्तवैर्चन्द्रस्तुतः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं व्यापरायण पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां योऽप्ययापितः यदा सर्वाणि भूतानि भवन्त्यादियुगागमे प्रलयन्ति पुनरेयुगक्षये यतनश्च प्रलयं तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रनाम